ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै ॐ नमः शिवाय। ॐ ॐ ॐ श्रीगुरुभ्यो नमो। गिरिचर्लवेणुगोपालदत्तात्रेय नमः। ओम भूर्भुवस्सुवतत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम श्रीमात्रे नमः। ओम सामं जामहीं ओम रां दों त्रं गं ओम नमः शिवाय वेङ्कटदत्तात्रेय नमः। ओम ऐं द्रौं द्रौं श्रीं वेङ्कटलक्ष्मीदेव्यै नमः। ओम ह्रीं रौं ह्रीं रौं विष्णुशक्तये नमः। ओम श्रीमात्रे नमः। ओम नमः शिवाय। ओम नमः शिवाय। ओम नमः शिवाय। लिंगोपनिषत्। ओम धर्म जिज्ञासा ज्ञानं बुद्धिश्च ज्ञानान् मोक्षकारणं मोक्षान् मुक्तिस्वरूपं तथा ब्रह्मज्ञानात् बुद्धिश्च लिङ्गैक्यं देहो लिङ्गभेदेन अज्ञानात् ज्ञानं बुद्धिश्च चतुर्वर्णानां धारणां कुर्यात् पशुपक्षिमृगकीटक लिङ्गधारणमुच्यते। पञ्चबन्धस्वरूपेण पञ्चबन्धज्ञानस्वरूपोः पिण्डाज्जननं तज्जननकाले धारणमुच्यते। सर्वलिङ्गं स्थापयति पाणिमन्त्रं पवित्रम् अयं मे हस्तो भगवान् इति धारयेत्। याते रुद्रशिवा तनूरघोरा पापकाशिनी रुद्रपते यदि वाचारुचित्रं वयं सोमव्रते तव मनस्तनूषु बिभ्रतः प्रजावन्तो आसीमहि असीमहि प्रजावन्तो असीमहि त्र्यम्बकं यजामहे त्र्यम्बकं यजामहे इति धारयेत्। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिह बन्धनात् मृत्योर्मुक्षीयमामृतात् इति धारयेत्। ब्राह्मणानां धारणां कुर्यात् पवित्रं ते विदतं ब्रह्मणस्पते। सोमा रुद्रायुवमेतान्यस्मे विश्वातनोषु भेषजानि दत्तम् अवश्यतं मुञ्चतं यन्नो अस्ति तनोषु बद्धं कृतमेनो अस्मात्। सोमापोषणा जनना रयिणां जननादिवो जनना पृथिव्याः जातो विश्वस्य भुवनस्य गोपौ देवा अकृण्णन्नमृतस्य नाभिम् इति प्राकठ्यं कुर्यात् न कुर्यात् पशु न कुर्यात् न कुर्यात् पशुभाषणम्। रौतानामुपनयनकाले धारणम् चतुर्दाश्रमसंन्यासा पञ्चमो लिङ्गधारणम्। अत्याश्रमाणां मध्ये लिङ्गधारी श्रेष्ठो भवति। शिरसि महादेवस्तिष्ठतो इति धारयेत्। अन्यायो न्यायः पृथिव्यापस्तेजो वायुराकाश इति पञ्चस्वरूपं लिङ्गम्। पक्षोत्रनेत्रजिह्वाग्राणपञ्चस्वरूपमिति लिङ्गम्। रेतो बुद्ध्यापमनःस्वरूपमिति लिङ्गम्। सङ्कल्प इति लिङ्गम्। ज्योतिरह विरजा विपाप्मां भूयासं स्वरूपमिति लिङ्गम्। व्रतं चरेत् सन्तिष्ठेर्नियमेन सर्वं शाम्भवी रूपं शाम्भवी विद्योच्यते। चरेदेतानि सूत्राणि पञ्चमुखं पञ्चस्वरूपं पञ्चाक्षरं पञ्चसूत्रं ज्ञानं यद्यर्भवत्येव ज्ञानाधारणं लिङ्गदेहप्रकार उच्यते। शिरः पाणिपादपायूपस्थं सर्वं लिङ्गस्वरूपं ब्राह्मणो वदेत्। ओङ्कारो बाणः शक्तिरेव पीठं सिन्धूरवर्णं सर्वं लिङ्गस्वरूपं कैवल्यं केवलं विद्यात्।
व्यवहारपरः स्यात् प्राण एव प्राणः पूर्वं ब्रह्मापेशं विष्णुर्बाणः रुद्रः स्वरूपं सर्वभूतैरथा परित्याज्यश्च विग्रहमनुग्रहलिङ्गेषु शक्तिकपालेषु सर्ववशङ्करविद्यात् जातिविषयान् त्यजेत् श्रौतेषु धारणं वेदोक्तविधिना श्रौतं तद्रहितमश्रौतं सर्ववर्णेषु धारणं कैलाससिद्धिर्भवति धारणं के देहे कैलासस्वरूपं धारणं देहे कैवल्यस्वरूपं धारणं देहे प्रणवस्वरूपं धारणं देहे वेदस्वरूपं धारणं देहे ब्रह्मस्वरूपं धारणं देहे शिवस्वरूपं शिरसि बाणं बाहुनाभिपीठप्रकृतिरूपकं देहे धारणं यस्य न विद्यते तद्देहं न पश्येत् शिरः कपालं केशान्न कुर्यात् शिरः पीठं लिङ्गात्मकं सर्वं शाम्भवी विग्रहमुच्यते प्राणादिलिङ्गस्वरूपं गुरोल्लिङ्गं गुरुसम्भवात्मकं लिङ्गं प्रगुरोः ततः प्रथमं पतति प्रणवस्वरूपं लिङ्गं ब्रह्मलिङ्गं प्रकाशात्मकं लिङ्गं विद्यालिङ्गं ज्ञानस्वरूपं लिङ्गं प्रचरे शास्त्रात् लिङ्गस्वरूपेयं सिद्धिर्भविष्यति सर्वदेहेषु लिङ्गधारणं भवति इति वेदपुरुषो मन्यते महापुरुषो वेदं यो वेद स एव नित्यभूतस्थः स्याद्दैवलौकिकः पुरुषः स एवामुष्मिकपुरुष इति मन्यन्ते जीवात्मा परमात्मा च स एवोच्यते इष्टप्राणाभावेषु लिङ्गधारणं वदन्ति इष्टे धारणं तिस्रः पुरस्त्रिपदा विश्वचर्षणे पुरनाशे लिङ्गस्वरूपाज्ञा सिद्धिर्भवत्यवज्ञाने असति संयुक्तं लिङ्गं मोक्ष एव भवत्येव मोक्षमेव धारणं विद्यात् उशन्तीव मातरं कुर्यात् इत्येव वेदेत्युपनिषत् ॐ तत्सत् इति लिङ्गोपनिषत् सम्पूर्णम् ॐ नमः शिवाय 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 ॐ नमः शिवाय नमः शिवाय नमः शिवाय ॐ नमः शिवाय नमः शिवाय नमः शिवाय ॐ नमः शिवाय बिल्वोपनिषत् अथ वामदेवः परमेश्वरं वृष्टिस्थितिलयकारणमुमासहितं स्वशिरसा प्रणम्येति होवाच अदीहि भगवन् सर्वविद्यां सर्वरहस्यवरिष्ठां सदा सद्भिः पूज्यमानानि गूढां कया च पूजया सर्वपापं जपो ह्यपरात्पर शिवसायुज्यमाप्नोति केनैकेन वस्तुना मुक्तो भवति तं होवाच भगवान् सदाशिवः न वक्तव्यं न वक्तव्यं न वक्तव्यं न वक्तव्यं कदाचन मत्स्यरूपस्त्वयं ज्ञेयो बिल्ववृक्षो विधानतः एकेन बिल्वपत्रेण सन्तुष्टोऽस्मि महामुने न वक्तव्यं न वक्तव्यं न वक्तव्यं कदाचन मत्स्यरूपस्त्वयं ज्ञेयो बिल्ववृक्षो विधानतः एकेन बिल्वपत्रेण सन्तुष्टोऽस्मि महामुने इति ब्रुवन्तं परमेश्वरं पुनः प्रणम्येति होवाच भगवन् सर्वलोकेश सत्यज्ञानादिलक्षणः
लक्षण कथं पूजा प्रकर्तव्या त्वां तां वदस्व दयानिधे इति पुनः पृच्छन्तं वामदेवमालिङ्गेति यो वा लिङ्गेति होवाच बुद्धिमां स्वमिति ज्ञात्वा वक्ष्यामि मुनिसत्तम मम प्रियेण बिल्वेन त्वं कुरुष्व मदर्चनं द्रव्याणामुत्तमैर्लोके मम पूजा विधौ तव पत्रपुष्पाक्षतये दिव्यैः बिल्वपत्रै समर्चय बिल्वपत्रं विना पूजा व्यर्था भवति सर्वदा मम रूपमिति ज्ञेयं सर्वरूपं तदेव हि प्रातः स्नात्वा विधानेन सन्ध्याकर्मा समाप्य च भूतिरुद्राक्षभरणमुदीचीं दिशमाश्रये सद्यो जातादिभिर्मन्त्रैः नमस्कृत्य पुनः पुनः प्रदक्षिणत्रयं कृत्वा शिवरूपमिति स्फुटं देवीं ध्यायेत् तथा वृक्षे विष्णुरूपं च सर्वदा ब्रह्मरूपं च विज्ञेयं सर्वरूपं विभावयेत् वामदक्षिणमध्यस्थं ब्रह्मविष्णुशिवात्मकम् इन्द्रादयश्च वेक्षान्ता पृष्ठभागे व्यवस्थिता पृष्ठभागे मृतं यस्मादच्चयेन्मम पृष्ठये उत्तानबिल्वपत्रं च यः कुर्यान् मम मस्तके मम सायुज्यमाप्नोति नात्र कार्या विचारणा त्रिमूर्तिस्त्रिगुणं बहिर्वामग्निरूपं तथैव च ब्रह्मरूपं कलारूपं वेदरूपं महामुने पुरातनोऽहं पुरुषोऽहमीशो हिरण्मयोऽहं शिवरूपमस्मि सबिल्वरूपं सगुणात्मरूपं त्रिमूर्तिरूपं शिवरूपमस्मि पुरातनोऽहं पुरुषोऽहमीशो हिरण्मयोऽहं शिवरूपमस्मि सबिल्वरूपं सगुणात्मरूपं त्रिमूर्तिरूपं शिवरूपमस्मि पुरातनोऽहं पुरुषोऽहमीशो हिरण्मयोऽहं शिवरूपमस्मि सबिल्वरूपं सगुणात्मरूपं त्रिमूर्तिरूपं शिवरूपमस्मि पृष्ठभागे मृतं न्यस्तं देवैः ब्रह्मादिभिः पुरा उत्तानबिल्वपत्रेण पूजये सर्वसिद्धये तस्मात् सर्वप्रयत्नेन बिल्वपत्रै सदार्चय बिल्वपत्रं विना वस्तु नास्ति किञ्चित् तवानघ तस्मात् सर्वप्रयत्नेन बिल्वपत्रै सदार्चय उत्तानपत्रपूजां च यः कुर्यान् मम मस्तके इहलोकेऽखिलं सौख्यं प्राप्नोत्यन्ते पुरे मम तिष्ठत्येव महावीरः पुनर्जन्म विवर्जितः शोधकैर्बिल्वपत्रैश्च यः कुर्यान् मम पूजनं मम सान्निध्यमाप्नोति प्रमथैः सह मोदते सत्यं सत्यं पुनः सत्यम् उद्धृत्य भुजमुच्यते बिल्वपूजनतो लोके मत्पूजायाः परा नहि त्रिसुपर्णं त्रिरुचां रूपं त्रिसुपर्णं त्रयीमयं त्रिगुणं त्रिजगन्मूर्तित्रयं शक्तित्रयं त्रिदृक् कालत्रयं च सवनत्रयं लिङ्गत्रयं त्रिपात् तेजस्त्रयमकारोकारमकार प्रणवात्मकं देवेषु ब्राह्मणोऽहं हि त्रिसुपर्णमयातितं मह्यं वै ब्राह्मणायेदं मया विज्ञप्तकामिकं दद्याद्ब्रह्मव्रूढवीरहत्यायाश्चान्यपातकैः मुक्तो कण्ठानन्दबोधो ब्रह्मपूजाय कल्पते ऋषुपर्णोपनिषदः पठनात् पङ्क्तिपावनः बोधको ह्यासहस्राद्वैः पङ्क्तिं पावयते ध्रुवम् त्रिसुपर्णश्रुतिर्हेषा निष्कृतौ त्रिदले रता श्रद्धस्त्व विद्वन्नाद्यं तदिति वेदानुशासनम् अखण्डानन्दसम्बोधमयो यस्मादहं मुने
विन्यस्तामृतभागेन सुपन्नेन वकुण्डयः कुण्ठय अमृतं मोक्षवाचन्तु तेनात्मदवकुण्ठनात् प्राप्येते भोगमोक्षौहि तित्यन्ते मदनुग्रहात् उत्तानभागपन्नेन मूर्ध्निमे न्युग्यमर्पयेत् मोक्षे मृतावकुण्ठोऽहं कुण्ठोऽहं भवेयं तव कामधुक् येन केन प्रकारेण बिल्वकेनापि मां यजा तीर्थदानतपो योगस्वाध्यायानैव तत्समाः बिल्वं विदानतः स्वास्थाप्य वर्धयित्वा च तद्धलैः यः पूजयति मां भक्त्या सोऽहमेव न संशयः य एतदधीते ब्रह्माः भवति य एतदधीते ब्रह्माः अवब्रह्माः भवति वर्णस्तेयस्तेयी भवति सुरापाय्यपायी भवति गुरुवधूगाम्यगामी भवति महापातकोपपातकेभ्यो केभ्यः पूतो भवति न च पुनरावर्तते न च पुनरावर्तते न च पुनरावर्तते ॐ सत्यम् इति बिल्वोपनिषत् सम्पूर्णं नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय ओम नमः शिवाय नमः शिवाय नमः शिवाय नमो नमः ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय नमो नमः ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय नमो नमः लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ओम शांति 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 स्वस्ति।